इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्तां प्रवाचिका निधि झाः। अथ मुख्याः वार्ताः। भारत ऑस्ट्रेलिया देशयोः मध्ये 14तमा मन्त्रिस्तरीया वार्ता रणनीतिक विषयेषु चर्चा च अद्य नवदिल्ल्यां सञ्जातम्। उत्तराखण्डस्य उत्तरकाशी-मण्डले निर्माणाधीनस्य सिल्क्यारा सुरङ्गस्य अन्ते प्रबन्धानां 41 श्रमिकानां सुरक्षितरूपेण उद्धाराय साहाय्य उद्धार अभियानं प्रचलति। राजस्थाने कांग्रेस दलेन अद्य राज्य कांग्रेस समितेः मुख्यालये दलस्य अध्यक्षस्य मल्लिकार्जुन खड़गे इत्यस्य उपस्थितौ विधानसभा निर्वाचनार्थं स्वस्य घोषणापत्रं प्रकाशितम्। इस्राएलेन लश्कर ए तैयब्बाम् आतंकी संघटनस्य सूच्यां सम्मिलिता। अपि च क्रीडावार्तासु भारतीय क्रीडकः सूर्यकुमार यादवः आगामी 20x20 श्रृंखला क्रीडायाः दलनिरीक्षकः भविष्यति। अथ वार्ताः विशदीकृत्य। भारत ऑस्ट्रेलिया देशयोः मध्ये 14तमा मन्त्रिस्तरीया वार्ता रणनीतिक विषयेषु चर्चा च अद्य नवदिल्ल्यां सञ्जाता। विदेशमन्त्री डॉ. एस जयशंकरः ऑस्ट्रेलिया देशस्य विदेशमन्त्रिणा पेन्नी वोंग इत्यनया सह द्विपाक्षिक सम्बन्धानां विषये क्षेत्रीय वैश्विक विषयेषु च व्यापक चर्चां कृतवन्तौ। उत्तराखण्डस्य उत्तरकाशी-मण्डले निर्माणाधीनस्य सिल्क्यारा सुरङ्गस्य अन्ते प्रबद्धानां 41 श्रमिकानां सुरक्षितरूपेण उद्धाराय साहाय्य उद्धार अभियानं प्रचलति। प्रधानमन्त्रिणा श्री नरेन्द्रमोदिना उत्तराखण्डस्य राज्यस्य मुख्यमन्त्रिणा पुष्कर सिंह धामी इत्यनेन प्रबद्धानां श्रमिकानां सुरक्षा विषये दूरभाषया वार्ता कृता। आश्वासितं च यत् सर्वान् श्रमिकान् सुरक्षितरूपेण बहिः निष्कासयितुम् अस्माकं शीर्ष प्राथमिकता वर्तते। अन्ताराष्ट्रिय सुरङ्गस्य भूमिगत स्थल संघटनस्य च अध्यक्षः अर्नाल्ड डिक्स दुर्घटनास्थले एव उपस्थितः अस्ति। तेनापि उक्तं यत् सर्वान् श्रमिकान् शीघ्रमेव सकुशलं बहिः निष्कासयिष्यन्ति। ध्येयास्पदं वर्तते यत् सुरङ्गस्य आभ्यन्तरे 6 इंच मितं यावत् नलिका स्थापयितुम् आपत् उद्धार कर्मचारिणः सफलाः जाताः, येन श्रमिकान् भोजनं, औषधीं, जलम् इत्यादि अन्यापि महत्वपूर्ण सहयोपयोगी सामग्रीं तत्र प्रदास्यते। राजस्थाने कांग्रेस दलेन अद्य राज्य कांग्रेस समितेः मुख्यालये दलस्य अध्यक्षस्य मल्लिकार्जुन खड़गे इत्यस्य उपस्थितौ विधानसभा निर्वाचनार्थं स्वस्य घोषणापत्रं प्रकाशितम्। अवसरेऽस्मिन् मुख्यमंत्री अशोक गहलोत, सचिन पायलट, पीसीसी प्रमुखाः गोविंद सिंह दातासरा, जितेंद्र सिंहः, मुकुल वांस्की, सीपी जोशी सहित अनेके वरिष्ठ दलनेतारः उपस्थिताः आसन्। कांग्रेसस्य घोषणापत्रस्य मुख्य उद्देश्यं कृषकाणां कृते स्वामीनाथन समितेः अनुशंसायाः अनुसारं एमएसपी नियमः आनेतुं वर्तते। चिरञ्जीवी स्वास्थ्य बीमा योजनायाः राशिः 25 लक्षरूप्यकात् 50 लक्षरूप्यकाणि यावत् वर्धयिष्यते। 10 लक्ष युवानः वृत्तिः अवसराः च प्रापयिष्यन्ति। पंचायत स्तरे सर्वकारीय वृत्त्यवसराणां नूतनं संवर्गसृजनं भविष्यति। सम्प्रति 50 रूप्यकेषु उपलभ्यमानम् उज्ज्वला लाभार्थिनां कृते 40 रूप्यकाणि यावत् न्यूनीकरिष्यते। राज्ये शिक्षा अधिकारी नियमाः आनयिष्यते। अप्रशासनिक संस्थासु 10-12 कक्षां यावत् निःशुल्कं शिक्षां प्रदास्यते। विदेशमन्त्री डॉ. एस जयशंकरः अद्य दक्षिण अफ्रीका देशेन आयोज्यमाणे ब्रिक्स इति शिखर सम्मेलने अन्तर्जालीय माध्यमेन भारतस्य प्रतिनिधित्वं करिष्यति।
समागमे अस्मिन् ब्राज़ील, रूस्, चीन, दक्षिण अफ्रीका चेत्यादयः देशानां नेतारः भागं भजिष्यन्ति। अथ इस्राएल हमास इत्यनयोः मध्ये प्रचलितस्य युद्धस्य विषये पश्चिम एशियायाः स्थितेः उपरि चापि चर्चा करिष्यन्ति। संयुक्तराष्ट्रस्य महासचिवः एंटोनियो गुटेरेस् यः तत्कालमेव युद्धविरामस्य आह्वानं कुर्वन्नस्ति, सः अपि समागमे उपस्थितः भविष्यति। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन AIR चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। इस्राएलेन लश्कर ए तैयब्बाम् आतङ्की संघटनस्य सूच्यां सम्मिलिता। मुम्बय्यां 2008 वर्षे नवंबर मासस्य 25 दिनाङ्के आतङ्कवादी प्रहारस्य 15 वर्षाणि भविष्यति। एतस्मिन् समये इस्राएलस्य दूतावासेन प्रोक्तं यत् निर्णयोऽयं स्वयमेव इस्राएलेन विहितः, न तु भारत प्रशासनस्य अनुरोधेन। इस्राएलस्य दूतावासेन समुदीरितं यत् लश्कर ए तैयब्बा एकं निन्दनीयम् आतङ्कवादी संघटनं वर्तते, यः भारतीयजनानाम् अन्येषां च हत्यायाः कारणम् अस्ति। पाकिस्तानतः सञ्चालितं लश्कर ए तैयब्बा संघटनस्य प्राथमिक उद्देश्यं कश्मीरे भारतीय सैन्यबलस्योपरि प्रहारः वर्तते। भारतीय क्रिकेट क्रीडकः सूर्यकुमार यादवः आगामी 2020 श्रृङ्खला क्रीडायाः दलनिरीक्षकः भविष्यति, यस्यारम्भः नवंबर मासस्य 23 दिनाङ्के विशाखापत्तनम नगरे भविष्यति। प्राक् त्रिप्रतिस्पर्धासु ऋतुराज गायकवाडः उपनायकत्वस्य भूमिकां निर्वक्ष्यति। क्रीडासमूहे ईशान किशन, यशस्वी जायसवाल, तिलक वर्मा, रिंकू सिंह, जितेश शर्मा, वाशिंगटन सुंदर, अक्षर पटेल, शिवम दुबे, रवि बिश्नोई, अर्शदीप सिंहः, प्रसिद्ध कृष्णा, अवेश खान, मुकेश कुमारः च सम्मिलिताः भविष्यन्ति। भारतान्तराष्ट्रिय चलच्चित्र महोत्सवे भारतीय पैनोरमा इति अद्य गोवायां समारब्धः। अस्मिन् खण्डे 25 फीचर चलच्चित्रं, 20 गैर फीचर इति चलच्चित्रं च प्रदर्शयिष्यते। भारतीय पैनोरमा खण्डस्य उद्घाटनं मलयालम चलच्चित्रेण आत्तम इत्यनेन अभवत्, यस्य निर्देशकः आनन्द एकरसाही इति अस्ति। मानी लांगजम इत्यनेन निर्देशितं एंड्रो ड्रीम्स इति वृत्तिचित्रं नॉन फीचर चलच्चित्रखण्डे उद्घाटन चलच्चित्ररूपेण अभवत्। भारतीय पैनोरमा इति विभागे प्रदर्शयिष्यमाणानाम् अन्येषु चलच्चित्रेषु विवेक अग्निहोत्री निर्देशितस्य हिंदी चलच्चित्रस्य द वैक्सीन वॉर, ऋषभ शेट्टी निर्देशितस्य कन्नड़ चलच्चित्रस्य कांतारा, कौशिक गांगुली निर्देशितस्य बंगाल चलच्चित्रस्य अर्धांगिनी समाविष्टानि च सन्ति। ह्यः कतरस्य दोहा क्षेत्रे आयोज्यमाणायां प्रतिस्पर्धायां स्वस्वक्रीडां विजित्य भारतस्य पंकज आडवाणी, सौरव कौठरी च विश्व बिलियर्ड्स क्रीडा प्रतिस्पर्धायाः अन्तिमे चरणे प्रविष्टवन्तौ। प्रख्यात नेत्ररोग विशेषज्ञः शंकर नेत्रालयस्य संस्थापकः डॉक्टर एस बद्रीनाथस्य देहावसाने प्रधानमन्त्रिणा श्री नरेन्द्र मोदिना अद्य शोकं प्रकटितम्। अद्य एकस्मिन् परान्तर्जालीय सन्देशे श्री मोदी अवदत् यत् नेत्र संरक्षण क्षेत्रे डॉक्टर बद्रीनाथस्य योगदानं निरन्तरं सेवां च उत्तमः पदक्षेपः तेन विहितः। तेन इदमपि प्रोक्तं यत् डॉक्टर बद्रीनाथस्य कार्यं यूनः प्रेरयिष्यति। दृश्यमाध्यमस्य महत्त्वं प्रकाशयितुं, वैश्विक वार्तालापस्य आकारं प्रदानाय, सम्भाव्य भूमिकां च आज्ञापयितुम् अद्य सम्पूर्णे विश्वे दूरदर्शनः दिवसः आमान्यते इति वार्ताः।